नमस्सर्वेभ्यः। अद्य प्रौढमनोरमायाः स्वादिसन्धिप्रकरणे तृतीयः पाठः। अक्टोबर् मासस्य 18 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ध्यायन् परं ब्रह्मस्मारं स्मारं गुरोर्गिरः सिद्धान्तकौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्। I'm extremely sorry for the delay. I have some issues with the screen sharing, so I had to request Paul's help, and it took some time to set up the slideshow. So, अद्य पंचसन्धि प्रकरणे अन्तिमः पाठः। स्वादिसन्धि प्रकरणस्य अन्तिमः भागः अवशिष्टः अस्ति। रोसुपि इति अग्रिमं सूत्रम्। अन्नः रेफादेशः स्यात् न तु सुपि इति सूत्रार्थः कौमुद्यां दीयते। रोः अपवादः। ऋत्वप्रकरणं पश्यामश्चेत् ससजुषो रुः सकारान्तस्य शब्दस्य ऋत्वं भवति वदान्ते, पदस्य सकारान्तस्य पदस्य ऋत्वं भवति। ततः अहन् इति सूत्रमस्ति। अहन् इति शब्दस्यापि ऋत्वं भवति। पदान्तस्य अहन् इत्यस्य ऋत्वं भवति इत्यर्थः। अहन् इति शब्दः सकारान्तः न, तथापि विशिष्य ऋत्वं विधीयते। तस्य अपवादत्वेन असुपि रः। सुपि परे ऋत्वं भवति, असुपि परे रेफादेशः भवति। ऋत्वस्य रेफादेशस्य च व्यत्ययः अन्तरः अस्ति, जानीमः। यथा खशि च अतोरोरप्लुतादप्लुते इत्यादीनि सूत्राणि रोरेव भवन्ति, न तु केवलस्य रेफस्य। अतः अन्हः रेफादेशः स्यात् न तु सुपि। सो सुपि न भवति, तद्भिन्नस्थले रेफः भवति। सुपि परे तु ऋत्वं भवति इति सूत्रार्थः। अहरहः अहर्गणः इति दीयते। अहः अहः इति स्थिते अहन् अहन् इत्यस्ति। तत्र उभयोः अहन् शब्दयोः प्रथमस्य अहन् शब्दस्य असुपि परे रेफः भवति। पुनः अन्ते यः अस्ति अन्ते तु असुपि सुपरकत्वं नास्ति। अतः तत्रापि उभयत्र रेफादेशः अहरहः इति रूपम्। एवम् अहर्गणः उभयत्रापि रेफः श्रूयते। असुपि किम् अहोभ्याम् अहन्भ्यां सुप्रत्यये परे ऋत्वं भवति। ऋत्वे कृते हशिच इत्यनेन उत्वम् अहोभ्याम् इति रूपम्। अत्र अहन् इति ऋत्वम्। एतत्तु कौमुद्याम् अस्ति। प्रौढमनोरमायां रोसुपि इति सूत्रस्य विषये किमपि नोच्यते। तत्र एकं वार्तिकमस्ति। रूपरात्रिरथन्तरेषु ऋत्वं वाच्यम्। अहन् शब्दस्य एतेषु परेषु ऋत्वम्। वस्तुतः रोसुपि इत्यनेन रेफादेशः स्यात्, किन्तु तद्बाधित्वा ऋत्वमेव विधीयते। अहो रूपं किं प्रयोजनम्? उत्वमेव प्रयोजनम्। हशिच इत्यनेन उत्वे अह उ रूपम्, आद्गुणः इत्यनेन गुणे अहो रूपम्। एवम् अहोरात्रः गतमहो रात्रिरेषा। अहः गतं रात्रिः एषा इति अहन् शब्दस्य रात्रिशब्दे परे ऋत्वं रोः उत्वं गतमहो रात्रिरेषा भिन्नं पदम्। एकदेशविकृतस्य अनन्यत्वाद् अहोरात्रः। गतमहो रात्रिरेषा इत्यत्र तु अहन् इति भिन्नं पदं, रात्रिः इति पृथक् पदं। समासः भवति अहश्च रात्रिश्च इति। तत्र अहोरात्रः, तत्रापि ऋत्वं भवति अहोरात्रः। तत्र कः प्रश्नः? अहोरात्रः इत्यत्र अहस्सर्वैकदेश संख्यातपुण्याच्च रात्रेः इति अच् समासान्तः। यथा महाराजः राजन् शब्दः समासे तत्पुरुषसमासे राजाः सखिभ्यश्टच् इत्यनेन टच् समासान्तः विधीयते। सः अकारान्तः सम्पद्यते। अतएव राजा राजानौ राजानः, किन्तु महाराजः महाराजौ महाराजाः
अकारान्तत्वम् एवम् अत्रापि रात्रिशब्दस्य अकारान्तत्वं सम्पाद्यते तदा रात्र इति भवति अयं रात्रिशब्दो वा इति प्रश्नः should we do rutva here or not is it still रात्रिशब्द एकदेशविकृतम् अनन्यवत् यस्य पदस्य कश्चन एकः भागः एव विकृतः सः अन्यः न so when we change a small part of something it does not cease to be that I mean it does not change its identity अतः अकारान्तत्वे कृते अपि अयं रात्रिशब्द एव अतः अत्रापि रूपरात्रि अर्थान्तरेषु ऋत्वं वाच्यम् इत्यनेन ऋत्वं भवति अहोरात्रः इति रूपम् रात्राह्नाः इति पुंस्त्वम् रात्रिशब्दः स्त्रीलिङ्गः किन्तु रात्र यदा समासान्तः क्रियते तदा रात्राह्नाः पुंसि इति सूत्रमस्ति तेन पुंस्त्वम् अपि भवति अहोरात्रः इत्यत्र अहोरथान्तरं रूप रात्रि रथान्तरेषु ऋत्वं भवति अहन् शब्दस्य अन्यत्र असुपि रेफः सुपि ऋत्वम् इति नियमः अहरादीनां पत्यादिषु वा रेफः इत्यपि वार्तिकमस्ति विसर्गापवादः अहन् पति इत्यस्ति अहः पतिः इति समासे अहन् पति इति स्थिते रोसुपि इत्यनेन रेफः भवति खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः भवति इदानीं किं करणीयम् इति प्रश्नः वस्तुतः कुप्वोः कः पौच इत्यनेन उपध्मानीयः स्यात् किन्तु अनेन वार्तिकेन विकल्पेन रेफादेशः विसर्गस्य रेफादेशः विधीयते क्षम्यतां विसर्गस्य अपवादत्वेन रेफादेशः विधीयते इंस्टेड ऑफ विसर्ग अहर् पति सो खरवसानयोर्विसर्जनीयः इत्यस्य अपवादत्वेन रेफस्य स्थाने रेफ एव भवति तदा अहर्पतिः इति रूपं सिद्ध्यति अहर्पतिः गीर्पतिः धूर्पतिः सर्वत्र विसर्गस्य अपवादत्वेन रेफादेशः पक्षे विसर्ग उपध्मानीयौ पक्षे नाम वा रेफः रेफस्य रेफादेशः वैकल्पिकः तदा किं भवति न भवति चेत् खर्वसानयोर्विसर्जनीयः इत्यनेन विसर्गः कुप्वोः कः पौच इत्यनेन उपध्मानीयः भवत्येव अतः अहः पतिः इत्यपि रूपम् अहः पतिः इत्यपि रूपम् विसर्गस्य एकं रूपम् उपध्मानीयस्य एकं रेफस्य एकम् एवं त्रीणि रूपाणि सम्भवन्ति अहरादीनाम् इति some characters are missing in this because that's what we changed our system. It was not being displayed from my system, so there is some font problem. So just the visarga or that aharadinam iti pratike. So aharadinam patyadishu iti uchyate. Ubhayatra adishabdaha prakare. Prakararthakaha adishabdaha. अहस्सदृशानाम् इति वस्तुतः गणः नास्ति सर्वदा यत्र गणः दीयते he generally gives a class say स्वादयः अथवा सर्वादीनि सर्वनामानि इत्युक्ते सर्वादि सर्व विश्व उभ उभय इति गणः पठितः अत्र तु विशिष्य गणः नास्ति अहः शब्दः हन् शब्दः पति शब्दः अस्ति तत्सदृशानां शब्दानां यथा गीर्पतिः धूर्पतिः इत्यपि अस्ति प्रयोगमाश्रित्य अन्येषामपि भवति उभयत्र आदिशब्दः प्रकारे तेन स्वर्चक्षो रथिनः सत्यशुष्मः विप्रः कविः काव्येम स्वर्चन स्वर्चक्ष इत्यस्ति स्वर्चक्ष इति स्थिते तत्रापि विसर्गस्य अपवादत्वेन रेफः एवं स्वर्चना इत्यत्रापि स्वर्चना इत्यत्र रेफस्य स्थाने रेफादेशः दृश्यते अन्यत्र अपि not just in this context but in both cases based on prayoga we can take similar words. अग्रिमं सूत्रमस्ति ढ्रलोपे पूर्वस्य दीर्घोणः ढरेफौ लोपयतीति तथा ढ्रलोपः नाम ढरेफौ लोपयति यस्मिन् वर्णे परतः ढकारस्य लोपो भवति अथवा रेफस्य लोपो भवति
तस्मिन् वर्णे परे अर्थात ढकार रेफात्मके परे ढोढे लोपः रोरि इत्यनेन ढकारस्य ढकारे परे लोपः रेफस्य रेफे परे लोपः विधीयते तथा लोपे कृते तस्मिन् ढकारे रेफे वा परे पूर्वस्य अणः दीर्घः स्यात् पूर्वत्र विद्यमानस्य अण् सर्वदा पूर्वणकारेण अ इ उ इत्येतेषां दीर्घः भवति पुनारमते पुनर्रमते इत्यस्ति तत्र रोरि इत्यनेन रेफस्य लोपः पुनरमते इति स्थिते तत्र अकारस्य दीर्घे पुनारमते हरिरम्यः हरिरम्यः रोरि इत्यनेन लोपे इकारस्य दीर्घे हरिरम्यः एवं शम्भूराजते शम्भुराजते रेफस्य लोपे पूर्वस्य उकारस्य दीर्घे शम्भूराजते एवं ढकारस्य विषये अपि भवति अणः किं त्रिढः वृढः इति दत्तम् त्रिहु हिंसायां वृहु उद्यमने इत्यस्ति तत्र त्रिढो वृढ इति प्रतीकं स्वीकृत्य मनोरमायाम् ऊदित्वेन वेट्कत्वात् यस्य विभाषा इति निष्ठायां न इट् ढत्व धत्व ष्टुत्व ढलोपाः त्रिहु वृहु इति ऊदित् धातवः ऊकारः इत् यत्र यत्र ऊकारः इत्संज्ञां प्राप्नोति तत्र स्वरति सूति सूयति धूञ् ऊदितो वा इति सूत्रमस्ति आर्धधातुकस्य ड्वलादेः इत्यनेन इडागमः विधीयते सः इट् विकल्पेन भवति so wherever the dhatu happens to be udit dirgha ukara as it then the idagama is vikalpa atah idaga that is the general thing kintu nisthayam kim bhavati yasya vibhasha all those which are weight that is va it all those dhatus which are characterized as weight that is all these swarati suti suyati dhun yudit those which have optional it in other cases will not have idagama in nishtha nishtha is taktavatu yasya vibhasha ityasti yasya dhatoh anyatra kutrapi vibhashaya it vidhiyate tasya dhatoh nisthayam it na bhavati atah trih ta निष्ठा इत्यनेन क्त प्रत्ययः भूतार्थे तत्र होढः इति सूत्रमस्ति झलि पदान्ते च हकारस्य ढकारः त्रिढ त झषस्तथोर्धोधः इत्यनेन तकारस्य धकारः त्रिढ ध ष्टुनाष्टुः इत्यनेन ष्टुत्वं त्रिढ ढ इदानीं ढोढे लोपः इत्यनेन ढकारस्य लोपः ओके सो त्रिढ ढ इत्यत्र पूर्वढकारस्य लोपे त्रिढ इदानीम् अयम् अण् न ढलोपे पूर्वस्य अण एव दीर्घं विधीयते ऋकारः अण् न अतः अत्र दीर्घः न भवति इति प्रत्युदाहरणम् अत एव अणः किं त्रिढः वृढः इति दत्तं दीक्षितैः अनण्त्वात् ऋकारस्य दीर्घः न भवति यत्तु प्राचा प्रत्युदाहृतं दृढ इति तन्न इदानीं अत्र कः प्रश्नः दीक्षितैः त्रिढः वृढः इति दीयते त्रिः धातोः त्रिहु इति धातुः तत्र त्रिः इति स्थिते तस्य क्तप्रत्ययः अथवा वृह इति स्थिते तस्य तप्रत्ययः इति दीयते किन्तु पूर्वत्र प्राचां ग्रन्थे दृढः इति दत्तं दे साउंड सिमिलर दृढः दृढः वृढः किन्तु दृढ इति उदाहरणं न युक्तं किमर्थं तत्र ढलोपस्यैव अभावात् यत्र ढोढे लोपः इत्यनेन ढलोपः भवति तत्रैव ढलोपे पूर्वस्य दीर्घोणः इत्यस्य प्रवृत्तिः दृढः इत्यत्र तु ढलोपस्यैव प्रवृत्तिः न भवति किमर्थं कथं निष्पत्तिः दृढशब्दस्य तथा हि दृढः स्थूलबलयोः इति सूत्रेण दृम्हेः नकार हकारयोः लोपः तकारस्य ढत्वं च निपात्यते
न तु असिद्धकाण्डस्थधत्वस्य इह प्रवृत्तिः दादेर्धातोर्घः इति घत्वेन बाधात्. If you look at the previous prakriya, how did we derive vrudha? So nishtha hodhaha ityanena dhatvam dhakaramashritya chashastathordhodhaha ityanena dhatvam punaha shtutvam shtutve krute dhakarasya dhakaraparakatvam asti. Kintu अत्र किं भवति दृह दृम्ह इति धातुः तत्र निष्ठायां परतः होढः इति न प्रवर्तते. वी कैनॉट अप्लाई होढः. किमर्थं? होढः इत्यस्य अग्रिमं सूत्रमस्ति दादेर् धातोर् घः. यदि धातुः दकारादिर्भवति तर्हि ढत्वं बाधित्वा घत्वं प्रवर्तते. कवर्गस्य चतुर्थाक्षरः घः. यथा दुह धातोः दुघ इति घकारः भवति. एवं द्रुह इत्यस्य दृघ इत्यादि. यदि धातुः दकारादिः तर्हि ढत्वं न भवति, घत्वं भवति. यदि घत्वं भवति तर्हि ढकारस्य अत्र प्राप्तिरेव न भवति. If we apply dader dhaturgah, we cannot have the dhakara at all. So how do we derive dridhah? Nipatanat. Sutre prayuktatvat nipatyate. Kim nipatyate? दृढ़ः स्थूलबलयोः इति सूत्रेण दृम्हेः दृम्ह इति धातुः दृङ्ह अनुस्वारः अस्ति. अनुस्वारः नकारात् निष्पन्नः. नश्चापदान्तस्य चलि इत्यनेन अनुस्वारः. अतः वस्तुतः दृ न ह इति नकारः. दृम्हेः नकार हकारयोः लोपः. सो दृन्ह त इत्यस्ति. तत्र नकारस्य लोपः हकारस्यापि लोपः. takarasya dhatvam, and takara is directly converted to dhakara. All these three are by nipatana. Siddha prakriyasya nirdeshah nipatanam. Yatra prakriyam nirvodhum sutram nasti tatra nipatanat siddhyati. Ataha sakshat anena nipatanenaiva nakarasya lopaha hakarasya lopaha tatha takarasya dhatvam nipatyate. नतु असिद्ध काण्डस्थ ढत्वस्य इह प्रवृत्तिः दादेर् धातोः इति घत्वेन बाधात्. So you cannot apply the usual dhatva there. So there are no two dhakaras. अतः ढोढे लोपः इत्यस्य प्रवृत्तिः नास्ति. तथा सति ढलोपे पूर्वस्य दीर्घोणः इत्यस्य प्रवृत्तिरपि न भवति. So it cannot be given as a प्रत्युदाहरणे for ढलोपे पूर्वस्य दीर्घोणः. न च इडभावः ढत्वञ्च निपात्यताम् धत्वष्टुत्व डलोपास्तु भविष्यन्त्येव इति वाच्यम्. The argument is, instead of doing all this in the nipatana, instead of removing the hakara, किं कृतमत्र नकारस्य हकारस्य लोपः तकारस्य ढत्वम् इत्युक्तम्. Instead of that, इडभावः अयं धातुः सेट् अतः इडभावः नकारस्य लोपः हकारस्य ढत्वम्. We can always do hakara for dhakara for hakara. होढः इत्यनेन यथा क्रियते तथा निपातनात् हकारस्य ढत्वं भवति इति वक्तुं शक्यते. तदा दृढ त अग्रे यद्यत् कार्यमस्ति झषस्तथोर्धोधः इत्यनेन धत्वं ष्टुनाष्टुः इति ष्टुत्वं ढोढे लोपः इति लोपः सर्वमपि शास्त्रदृष्ट्या भवन्त्येव किल इति. न च इडभावः ढत्वं च निपात्यताम् धत्वष्टुत्व ढलोपास्तु भविष्यन्त्येव इति वाच्यम्. किमर्थं? तथा सति परिदृढय्य इत्यत्र ल्यपि लघुपूर्वात् इति णेः अयादेशः न स्यात्. परिदृढी कन्या इत्यत्र अणिन्योः अनाश्रयोः गुरूपोत्तमयोः श्यङ्गोत्रे इति श्यङ् च स्यात् ढलोपस्य असिद्धत्वेन गुरूपोत्तमत्वात् इति भाष्ये स्थितम्. So if you do that, derive this from the normal ways, what happens when you are doing something else on this? इतः अग्रे यत्र कार्याणि क्रियन्ति यथा निच् क्रियते. इदानीं किम् उक्तं? दृढ ढ इ ढकारद्वयमस्ति किल.
हकारस्य ढत्वेन एकः निष्पन्नः निष्ठा तकारस्य धत्वे तस्य ष्टुनाष्टुः इति ष्टुत्वे एकः ढकारः ढकारद्वयमस्ति इदानीं ढोढे लोपः इत्यस्य असिद्धत्वात् ल्यपि लघुपूर्वात् इति अयादेशः करणीयः. Okay, we require an aya for the nich using lyapi laghu purvat. If the swara before the nich is a laghu swara, then there is ayadesha. Now, if we assume there are two dhakaras here, this is not laghu. संयोगे गुरु इत्यनेन पूर्वस्य ऋकारस्य गुरुत्वं सम्पद्यते तथा नेह अयादेशः न स्यात्. So if you go by the previous thing which Dikshita said, साक्षात् दृढ एक एव ढकारः अस्ति हकारः लुप्तः नकारोऽपि लुप्तः तर्हि अयं लघुपूर्वः. So this is लघुपूर्व because there is no संयोग following. यदि तु ढकारद्वयं तत्र अङ्गीक्रियते तर्हि ढलोपस्य असिद्धत्वात् यपि लघुपूर्वात् इति णेः अयादेशः न स्यात्. एवमेव परिदृढी कन्या इत्यस्ति तद्धितरूपं तत्र अणिन्योः अनार्षयोः गुरूपोत्तमयोः उपोत्तमः यदि गुरुवर्णः उत्तमः इस् द अन्तिमवर्णः उपोत्तमः इत्युक्ते द पेनल्टिमेट लेटर सः यदि गुरुः भवति तर्हि श्यङ् प्रत्ययः विधीयते. यदि अत्र ढकारद्वयम् अङ्गीक्रियते तर्हि अयं गुरूपोत्तमः उपोत्तमः गुरुः अतः श्यङ् स्यात् श्यङ् न इष्यते. पूर्वत्र निचः अयादेशः इष्यते लघुपूर्वादिति न सिद्ध्यति पुनश्च श्यङ् न इष्यते किन्तु गुरूपोत्तमत्वात् श्यङः प्रसक्तिः भवति. अतः दृढ इत्यत्र हकारस्य ढत्वम् इति नाङ्गीक्रियते नकार हकारयोर्लोपः तकारस्य ढकारः इत्येव निपातनम् अङ्गीकर्तव्यम्. एवं कृते ढोढे लोपः इत्यस्य अप्रवृत्त्या ढ्रलोपे पूर्वस्य दीर्घोणः इत्यस्य प्रसक्तिरेव नास्ति. यत्र प्रसक्तिः नास्ति तत्र प्रत्युदाहरणत्वेन कथं दीयते. अतः दृढः वृढः इत्येव दातव्यं न तु दृढः इति. यत्तु प्राचा व्याख्यातम्. There is another argument which is put forth to support दृढः. यत्तु प्राचा व्याख्यातम् दृम्हेरेव इदं निपातनं दृह वृद्धौ इति तु प्रकृत्यन्तरम्. Now they say there are two dhatus. दृम्ह इति एकः धातुः दृह वृद्धौ इति अपरः धातुः. प्रथमस्य धातोः दृढ इति निपातनं भवति. दृढवृद्धौ इति तु प्रकृत्यन्तरं धात्वन्तरम् इत्यर्थः. दट् इस् अ सेपरेट् धातु. तस्य किं भवति तस्य निष्ठायाम् आगमशास्त्रस्य अनित्यत्वात् इडभावे. अयमपि सेट् किन्तु अर्धधातुकस्य इड्वलादेः इति अनित्यम् इति क्वचिद् अङ्गीक्रियते. इन् सम् केसेस् इट् इस् ट्रीटेड् एस् अनित्य to account for some forms. अतः आगमशास्त्रस्य अनित्यत्वात् इडभावे इट् न भवति. वा द्रुहमुहष्णुहष्णिहाम् इत्यत्र वा इति योगविभागात् पक्षे घत्वा भावे. So they are doing a lot of running around. So होढः दादेर् धातोर्घः वा द्रुह मुह श्नुः श्निहाम् इति सूत्रमस्ति सूत्रक्रमः. हकारस्य ढकारः यदि धातुः दकारादिः तर्हि घकारः द्रुह मुह श्नुः श्निः एतेषां धातूनां तु वाघः विकल्पेन घत्वं पक्षे ढत्वं. So those dhatus druha muha shnuha shniha will have both ghakara and dhakara. तत्र तु दृह धातुः नास्ति तथापि वा इति योगविभागात् वा द्रुह मुह इष्टत्वा वा इति योगविभागः क्रियते. अतः सर्वे यत्र यत्र इष्यते प्रयोगे तत्र घत्वं विकल्प्यते. अतः योगविभागात् पक्षे घत्वा भावे यत्र घत्वं नास्ति तत्र होढः इति ढत्वं भवति. तथा ढत्वं कृत्वा ढलोपे पूर्वस्य दीर्घोणः इत्यनेन ढकारं लोपयित्वा तदा प्रत्युदाहरणं दीयते. So this pratyudaharana given as dridha is for a different dridha dhatu
दृढास्तूलबलयोः इति निपातनं तु दृम्ः इति धातोरेव दृढधातोः निपातनं नास्ति किन्तु कथञ्चित् ततः दृढ इति रूपं साध्यते इति क्वचित् समर्थ्यते तन्न तदपि न सम्भवति किमर्थम् उभयोरपि निपातन अभ्युपगमात् दृह् धातोः तथा दृह धातोः उभयोरपि दृढः इति निपातनम् इति अङ्गीकृतमस्ति तदाह वामनः सो वामनः धातुवृत्तिकारः वन ऑफ द धातुवृत्तीस् वास् रिटन् बै वामन अथ दृहिः प्रकृत्यन्तरमस्ति तस्यापि एतन् निपातनं नलोपवर्जम् दृह् इत्यत्र नलोपः करणीयः दृह् इत्यत्र तु नलोपः नास्ति किन्तु तस्यापि एतन् निपातनम् इति वामनेन स्पष्टम् उक्तमस्ति युक्तं च एतदपि युक्तमेव किमर्थम् अन्यथा हि अस्मात् नेः अयि न स्यात् श्यं च स्यात् now if we don't take this as nipatana then in this case what he told previously नेः अयादेशः न भवति लघुपूर्वत्वाभावात् गुरुपोत्तमत्वात् श्यं भवति इति यदुच्यते तदस्यापि भवति the same apatti is shown for this which is not desired. Okay, therefore we have to accept that both dhatus have the nipatana nipatanayatu hakarasya lopaha takarasya sakshat dhatvam अतः ढोढे लोपः इति ढलोपस्य अभावे ढलोपे पूर्वस्य दीर्घोणः इत्यस्य प्रसक्तिरेव नास्ति तथा सति प्रत्युदाहरणत्वेन अणः किं दृढः इति तन्न दातव्यम् इति दीक्षितानां मतम्. Any questions? अग्रे कौमुद्या उच्यते मनस् रथ इत्यत्र ऋत्वे कृते हशिच इति उत्वे रोरि इति लोपे च प्राप्ते मनस् रथ ससजुषोरुः इत्यनेन ऋत्वं मन ऋ रथ इदानीं हशिच इत्यनेन उत्वं करणीयं वा रोरि इत्यनेन रेफस्य लोपः करणीयः वा इति प्रश्नः. तत्र किमुच्यते परत्वात् विप्रतिषेधे परं कार्यम् इति सूत्रमस्ति तत्रैव इदं सूत्रम् उच्यते कौमुद्यां विप्रतिषेधे परं कार्यं तुल्यबलविरोधे परं कार्यं स्यात् यत्र उभयोः सूत्रयोः तुल्यबलत्वम् अर्थात् उभयोः स्वतन्त्र उदाहरणं विद्यते तत्र परं कार्यं रोरि इति परं हशिच इति अष्टमाध्याये अस्ति रोरि इति क्षम्यतां हशिच इति षष्ठाध्याये अस्ति रोरि इति अष्टमाध्याये अतः परत्वात् रोरि इत्येव स्यात् इति लोपे प्राप्ते पूर्वत्रा सिद्धम् इति रोरि इत्यस्य असिद्ध्यत्वात् उत्वमेव अष्टमाध्याये तृतीयपादे अस्ति रोरि हशिच इति तु षष्ठाध्याये पूर्वत्रा सिद्धम् इत्यनेन त्रिपाद्याः सिद्धत्वात् उत्वमेव भवति न तु लोपः. मनोरथः इति रूपं मनस् रथ मन ऊ रथ मन ऋ रथ हशिच इति उत्वे मन ऊ रथ आद्गुणः इत्यनेन गुणे मनोरथः उत्वमेवेति. मनोरमायां सिद्धासिद्धयोः अतुल्यबलत्वेन विप्रतिषेधे परम् इत्यस्य अप्रवृत्तौ निष्प्रतिपक्षत्वात् उत्वमेव भवति. One is siddha, the other is asiddha. Asiddha is invisible, so there is no virodha. Nishpratipakshatvat, there is no opponent. Only when there is an opponent, there is a clash. Yadi ubhayoh siddhatvam, tatraiva virodha bhavitum arhati. Atra tu nishpratipakshatvat. Pratipakshaha nama hashicha iti tu asti. Rori ityanena saha asya virodha kalpaniyaha. Kintu Rori iti tu asiddhaha. So when it cannot see Rori, there is no clash. If there is no clash, vipratishethe param karyam will not apply. Taduktam purvatra siddhe nasti vipratishethaha abhavar uttarasya. Sayam tu sadharanaha niyamaha. Purvatra siddhe nama trikandyam nasti vipratishet tripadyam nasti vipratishethaha. Vipratishethe param karyam iti na bhavati.
कुतो न भवति अभावात् उत्तरस्य उत्तरपरसूत्रस्य अभावात् सिंस परसूत्र इज असिद्ध we will not have vipratishetha operating in the tripadi एतेन विभक्तिकार्यं प्राक् पश्चात् उत्तमत्वे इत्यादि व्याख्यातम् अधशब्दस्य विषये अरसोसेर्दादुदोमः इति उत्तम उत्तम इत्यादि क्रियते किन्तु मुत्वात् पूर्वमेव विभक्तिकार्यं सो विभक्ति प्रत्ययः तत्र यद्यत् कार्यं सन्धिः तत्सर्वं कृत्वा अनन्तरमेव मुत्वं क्रियते नो चेत् यथा अद औ इत्यस्ति इदानीं किं करणीयं वृद्धिः करणीयः वा आदौ उत्तमत्वे वा इति प्रश्ने किं भवति यदि आदौ मुत्वं क्रियते तदा अमु औ अम्वौ इति रूपं स्यात् तथा न क्रियते आदौ वृद्धिः अदौ इति कृत्वा ततः मुत्वे अमु इति रूपं सिद्ध्यति अत एव विभक्तिकार्यं प्राक् पश्चात् उत्तमत्वे अन्यत् सर्वं कार्यं समाप्य अन्ते एव उत्तम मत्वं च क्रियते एतत्तदो सुलोपो अकोर अनैसमासे हलि इति अग्रिमं सूत्रम् अककारयोः एतत्तदोः यः सुः एतच्छब्दात् तच्छब्दाच्च यः सुप्रत्ययः तस्य लोपः स्यात् हलि हलिपरे लोपः भवति न तु नैसमासे इति सूत्रार्थः एष विष्णुः एष सुविष्णुः ससजुषोरुः इति ऋत्वे एष ऋ कर्वसान विसर्जनीयः इति विसर्गे क्षम्यताम् अत्र विसर्गः न भवति हशिच इत्यनेन उत्वे एषो विष्णुः इति स्यात् किन्तु न भवति you will not have एषो विष्णुः सु प्रत्ययस्यैव लोपः सो एष सु विष्णुः सु प्रत्ययस्य लोपे एष विष्णुः एवं स शम्भुः एतत्तदोः यः सुः तस्य लोपः स्यात् हलि हलि परे सु प्रत्ययस्य लोपः सूत्रे सु इति पृथक् पदं लुप्तषष्ठीकं सुलोपः इति उच्यते एतत्तदोः यः सुः तस्य लोपः इति क्रियते किमर्थं पृथक् पदम् एतत्तदोः गतसंख्याभिधायी यः सुः तस्य इत्यर्थः he takes su as a separate pada एतत्तदोः यः सुः तस्य लोपः he does not directly state एतत्तदोः सुलोपः किमर्थं कः अर्थः इदानीम् एतत्तदोः गतसंख्याभिधायी यः सुः यः सुप्रत्ययः एतच्छब्दगतां संख्याम् अभिधत्ते अथवा तच्छब्दगतां संख्याम् अभिधत्ते तस्य लोपः इत्यर्थः एतत्तदोः विहितः इति व्याख्याने तु परमस ददाति परमैष ददाति इत्यादौ न स्यात् if you don't treat it this way एतत्तदोः विहितस्य सोः लोपः इति कृते किं भवति समासे परमस परमश्चासौ सः च इति परमसः इत्यत्र सुलोपः न स्यात् तत्रापि इष्यते अतः एवं अर्थः क्रियते अर्थद्वारक संबंधाश्रयणे लिंगं तु अनैसमासे इति बोध्यम् so because he says अनैसमासे we know that we are taking this interpretation यदि समासे प्राप्तिरेव नास्ति तर्हि अनैसमासे इति निषेधः न वक्तव्यः निषेधः उच्यते इत्यनेनैव ज्ञायते एतादृशः अर्थः यत्र सुप्रत्ययः एतच्छब्दस्य संख्याम् अभिधत्ते अथवा तच्छब्दस्य संख्याम् अभिधत्ते तत्र सुलोपः भवति अकोः किम् एष को रुद्रः इति दीयते अककारयोः इति उक्तम् एतत् शब्दे वा तच्छब्दे वा ककारः नास्ति तर्हि अककारयोः इति किमर्थं वक्तव्यम् एष कः इति अकच् इति प्रत्ययः अस्ति अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इत्यनेन अकच् प्रत्ययः विधीयते तत् प्रत्ययान्तस्य लोपः न स्यात् इत्यतः अकोः नाम अककारयोः इति उच्यते किन्तु
तत्र साकच्कयोः शब्दान्तरत्वात् अप्रसङ्गः। एष इति शब्दः अस्ति, यदि अथवा एतद् इति शब्दः अस्ति, अकच् प्रत्यये कृते एतकद् इति भवति। प्राक् टेः, टेः प्राक् अकच् प्रत्ययः, अतः एतकद् इति भवति। एवं तद् इत्यस्ति चेत् तकद् इति भवति। साकच्कयोः शब्दान्तरत्वात् अयं भिन्नः शब्दः किल। एतत् शब्दः भिन्नः, एतकद् शब्दः भिन्नः। सूत्रे तु एतत् तदोः इत्येव उच्यते। तर्हि पुनः अककारयोः इति किमर्थं वक्तव्यम्? साकच्कयोः शब्दान्तरत्वात् अप्रसङ्गः इति प्रश्नः। एषक इति अकोः इति प्रतिषेधः एव तन्मध्यपतितः तद्ग्रहणेन गृह्यते इति परिभाषां ज्ञापयति इति भावः। वस्तुतः यदि अकच् प्रत्ययान्तः भिन्नः शब्दः तर्हि अकोः इति व्यर्थं सद् ज्ञापयति। किं ज्ञापयति? तन्मध्यपतितः तद्ग्रहणेन गृह्यते। यत्र मध्ये किञ्चित् आगमः वा यत्किञ्चित् भवति तद्ग्रहणेन गृह्यते। अयम् अकच् प्रत्ययः मध्ये भवति, अतः एतकत् शब्दः अपि एतत् शब्देनैव गृह्यते इति परिभाषा। सा परिभाषा अनेनैव ज्ञाप्यते। सो वाट् प्रूव्स् him saying akoho here itself proves that this paribhasha exists. Otherwise saying akaha is not necessary. Akaha akoho iti वचनं व्यर्थं सज्ञापयति तन्मध्यपतितः तद्ग्रहणेन गृह्यते इति। अकोः इति प्रतिषेधः एव ज्ञापयति। कौमुद्यां स्वादिसन्धिप्रकरणे अन्तिमं सूत्रमस्ति सोचिलोपे चेत् पादपूरणम्। सस् इत्यस्य सोः लोपः स्यात् अचि। पूर्वत्र तु हलि सर्वदा लोपः उक्तः, किन्तु अचि अपि सोः लोपः भवति तच्छब्दस्य। कदा? पादश्चेत् लोपे सत्येव पूर्येत। सो वृत्तविषये इट इज विथ रिगार्ड टू द मीटर्स ऑफ द छन्दस्। यदि लोपे कृते एव पादपूरणं भवति, पादपूरणे नियमाः सन्ति, एषः वर्णः लघुरेव भवेत् गुरुरेव भवेत् इत्यादि। लोपे कृते यदि पादपूरणं भवति तर्हि लोपः भवितुम् अर्हति। सेमाम् अविद्धि प्रभृतिं य ईशिषे। स इमाम् इत्यस्ति, सः इमाम् इति स्थिते यदि लोपः न क्रियते तर्हि स इमाम् इति भवति। सर इमाम् भो भगो अघो अपूर्वस्य इत्यनेन यत्वं तस्य लोपः लोपशाकल्यस्य स इमाम् इति भवति। स imam avidhi prabhratim. So there is an additional letter here. You cannot do sandhi purvatra siddham ittismat sandhi kartum na shakyate. Tada padaha na puryate. The pada will not have the required number of letters. Atah kim kriyate saka supratyayasya lopaha. Sa su ityukte suvaha lopaha. Sa ishishe iti sthite. क्षम्यतां स इमाम इति स्थिते आद् गुणः इत्यनेन गुणः, because this sutra is siddha 61134 is siddha, अतः स इमाम आद् गुणः इत्यनेन गुणे सेमाम इति रूपं सिद्ध्यति. So if you don't do the lopa स इमाम इति कृते पादः न पूर्यते, लोपे कृते सेमाम इत्यनेन तु पादः पूर्यते, अतः सोचि लोपे चेत् पादपूरणम् इत्यनेन लोपः क्रियते. इह ऋक्पाद एव गृह्यते इति वामनः. सो वामनस्य मतेन ऋचः पादाः एव गृह्यन्ते, अविशेषात् श्लोकपादोऽपि इति अपरे. किन्तु बहूनां मते साधारण श्लोकानां न तु केवलं ऋचाम् अन्येषां श्लोकानामपि पादाः गृह्यन्ते एव. सैष दाशरथी रामः इत्यस्ति, सैष स एष इति भवेत्. स एष इति स्थिते पादपूरणं न भवति, यतः अनुष्टुप् पादे अष्टौ अक्षराणि भवेयुः. स एष दाशरथी रामः इत्युक्ते 9 अक्षराणि, पादः न पूर्यते, अतः स एष सुप्रत्ययस्य लोपे वृद्धौ सैष दाशरथी रामः. लोपे चेत् इति किम्? लोपे पादपूरणं चेदेव अथवा लोपे सत्येव यदि पादः पूर्येत. स इत्क्षेति इत्यस्ति, स एवम् उक्त्वा, अतः वाक्ये. सो दिस् इस् अ वाक्य, नाट् अ छन्दोबद्ध थिंग. सो पादपूरणस्य प्रश्नः नास्ति, तर्हि लोपः न भवति. सो वी विल नॉट डू द लोप if it is not
required for Padapurana. सत्येव इति अवधारणं तु स्यश्छन्दसि बहुलम् इति पूर्वसूत्रात् बहुलग्रहण अनुवृत्त्या लभ्यते. सो लोपे सत्येव यदि पादः पूर्येत, लोपे सति पादः पूर्येत इति अनुक्त्वा लोपे सत्येव यदि पादः पूर्येत. It means if we do not do the lopa, it will not fit into the meter. Only if we do the lopa, it will fit into the meter. So in only such cases we do the lopa. तत् कथं लभ्यते? अवधारणं सत्येव इति अवधारणं लोपे चेत् पादपूरणम् इत्येव सूत्रे अस्ति. सत्येव इति अवधारणं तु स्यश्छन्दसि बहुलम् इति पूर्वसूत्रात् बहुलग्रहण अनुवृत्त्या लभ्यते. तत्र मनोरमायां बहुलग्रहणस्य विषये उच्यते तेन इह न सोऽहमाजन्म शुद्धानाम् इति कौमुद्यामेव प्रत्युदाहरणम्. अत्र किमस्ति? सः अहम् इत्यस्ति. यदि लोपः न क्रियते, सर् अहम् अतोरोरप्लुतादप्लुते इत्यनेन उत्वं सोऽहम् इति रूपम्. यदि लोपः क्रियते स अहम्, सकारस्य लोपे स अहम् साहमाजन्म शुद्धानाम् इति भवति. लोपे अकृते अपि पादः पूर्यते, लोपे कृते अपि पादः पूर्यते. Okay, so in both cases there is padapurana. So should we do lopa? We should not, because lopa applies only if the pada it fits to the meter after doing the lopa. If it does not fit without lopa, only then we apply lopa. Tena ihana sohamajanma shuddhanam bahulagrahaneti. Atayeva lopam vina padapurane api kvachit bhavati. He says because it is bahula. Bahula is always kvachit pravrittihi, kvachit apravrittihi, kvachit vibhasha, kvachit anyadeva. So kvachit, in a few cases, lopam vina padapurane api. Even though the meter fits even without doing the lopa, we see that lopa has been done. Sasma aram. So it is from some Veda. Saha asmai iti chhedaha. So saha asmai. Yadi lopaha na kriyate tarhi sosmai iti bhavati. No chet sasmai iti bhavati. Atra lopam vina api padaha puryate. Tathapi lopaha kritaha drishyate kintu kvachideva. So it's in rare cases. Mostly यदि लोपं विना पादः न पूर्यते, लोपे सत्येव पूर्यते, तत्रैव अस्य सूत्रस्य प्रवृत्तिः. सोचि लोपे चेत् पादपूरणम्. So सोस्मा अरं सास्मा अरं उभयथापि पादपूरणे सत्यपि लोपः कृतः बहुलग्रहणात् समर्थ्यते. So that is the end of Swadhisandhi Prakarana, and we have completed the Panchasandhi Prakarana of the Manoram. Okay. I think there was a mistake in shloka, sutra number in one of the sutras. I think it is Etattado Sulopaha. I'll correct it later. Any questions? No? Okay, so I'll upload these, and I'll also upload a few questions regarding the Visarga Sandhi and Swadhi Sandhi in the portal. So with that, I think we are done with this course. So thank you all for actually attending, because I know of many Vidwans who say that they don't have students who listen to Shastra Patha. So Kaumudi, till Kaumudi there are students, but above the Kaumudi, for actual Shastra Granthas, there are very few students who actually study it, and especially study it with interest. So it's been very nice teaching this course. Thank you. Dhyayan param brahma smaram smarang guror giraha
Siddhanta Kaumudi Vyakhyam Kurmah Prodhamanoramam. Yeah, Shrameva Jayate. Shrameva Jayate. Rather, yeah, we were also talking about it. It should have been Shramaha Eva. That is definitely not Padapurana. So, yes, Sadagopanji. Thank you. Ah, so, yeah, thank you also. So what next is, I don't know, I mean, yeah, Prodhamanurama is over, so I guess I'll take a break for some days because there are some things. On the Shastra thing, I want to do Paribhasha in the Shekhara, probably, but that will probably not start anytime soon, not within the next few months at least. Probably after a few months, I might start Paribhasha in the Shekhara. So for now, it's just the Tinganta Prakriya course. Okay, so but I'll start sometime. Yeah, sure. I'll definitely do it because I mean, as I said, teachers, at least to stay in touch with the Shastra, we need to teach. Teaching is the only way to stay in touch with the Shastra. And yeah, Dinadurdhvam Ashabditakaha is a saying. Kshanadurdhvam Atarkikaha, Dinadurdhvam Ashabdikaha. So Vyakarana, if he does not touch the Shastra for one day, he is not a Vyakarana because he tends to forget. The Shastra is very, very treacherous. And so, I mean, Tarka is even more. Kshanadurdhvam atarkikaha. So, if you lose it for a kshana, there is no this. So, yeah, I will start. Yeah, the Kaumudi also, we've stopped at Karaka. I should start the Samasa part of it. I will. I'll decide which is next and we'll surely do it. Keep in touch. So, yeah, this question, Shrama Eva, how is the Lopa? There is no Lopa. It is wrong. I mean, so it should have been Shrama Eva Jayate. It's probably done with, you know, I mean, it's a mistake, an error. So you cannot justify it. Shrama Eva Jayate. There is no Shishta Prayoga to justify it. And it is not a Padapurana. So you cannot use this sutra. It's plain wrong. So, Shrama Eva Ityeva Bhavet. It's probably Satyameva Jayate. It's Anukaranat Shrameva Jayate. It is Yat. Yes, Sadagopan Mahodaya. Prashna अस्ति वा अथवा अस्य I think you're self-muted. You should unmute yourself. Huh. No, probably, I don't know. Probably it is Shram Eva Jayate. Shram in Hindi is whatever we are talking about. Shram. Yeah, but then, yeah. So, yeah, you can say that, but then the rules of Sanskrit certainly will not apply. Yeah, that's also. If it is taken as a tagline, yeah. So, thank you. Shama. Thank you. Yeah, thank you. And then this last saying you said is, what is it? If you don't do it for a day or do it for a Kshanadurdhvam, Dinadurdhvam send it by Ashabdika. email. I want to. You send it in Devanagari by email. Yeah, sure. I would like to. Yeah, sure. Thank you. Yeah, Thank you. thank you. It will remind me. Yeah, sure. That's Thank you. Such a nice, Vilama. excellent experience. Not that I understood everything. No. Shastra is like that. You should read more. I mean, if you go to the Laghu Shabda in the Shekhara, you will understand Prodhamanurama very easily. That is how Shastra is always. You go further on only then. I mean, now Siddhanta Kaumudi at least should be pretty clear with Manorama. So, yes, Muttulakshmi. Blessings. Yeah, thank you very much. Yeah, it was really very interesting course. Yeah, thank you. So, Yeah, and really looking forward to doing further. yeah, sure, definitely. As I said, Yeah, for yeah. myself, I'll keep doing these. So, it will be nice to have you all again. And that Samasa CD, I was not able to access the site and get it. Is it?
So many times I put in the money, it was not going through. Is it? So just send me one Ah. mail. I will forward it to the administrator. He should be Yeah. able to help you. Yeah. Please send me Yeah, one I'll do email. that. Yeah, Yeah. yeah, I'll do that. Yeah. Yeah. Sure. Thank you so much, and really it was Yeah. very nice of you to have taught us. Thank you.